गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरुवे नमः। ओम नारायणं नमः। ओम परमात्मने नमः। ओम श्री नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं मङ्गलं यतेगिरि तत्प्रणपातमं वन्दे परमानन्दमाधवम्। श्रीमद्भगवद्गीता प्रथम अध्याय। अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवाश्चैव किं कुर्वन् सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनं ब्रवीत्। पश्चातां पाण्डुपुत्राणाम् आचार्यमूर्तिं च मां व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुन समर्जुनि युयुधान विराटश्च द्रुपदश्च महारथः। द्रुतकेतुस्ते कीटानकाशे राजश्च वीर्यवान् कुरुचित् कुन्तीध्वजश्च शैवश्च नरपुङ्गवः। युधामनुश्च विक्रान्तो तमोजश्च वीर्यवान् सौभद्रो द्रुपदेयश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाजितानि बोधयुजोत्तम नायकां सन्न्याससंज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय असौस्तामादिकर्णश्च सौमदत्तिश्च चैव च अन्ये च बहवः शूरमजस्ते चरित्रजीविताः नानाशस्त्रप्रहरणाः सर्वे युधविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्युदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथाभागमवस्थिताः भीष्ममेवाभिरक्ष्यन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरुक्रोधः पितामहः सिंहनादं विनोदोच्च शङ्खं दद्मो प्रतापवान्। ततस्तेति हरिश्च बलवानकगोमुखः सहसैवाभ्यनन्दन्तः सशब्दतुमुलोऽभवत्। ततस्ते हरियुक्ते महति सदने स्थितो माधवः पाण्डवाश्चैव दिग्दोषं प्रदत्मतो पाञ्चजन्यं ऋषिकेश देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महासङ्घं भीमकर्मां द्रुपदम्। अनन्तविजयराजा कुन्तीपुत्र युधिष्ठिरः नकुलसहदेवश्च सुखसमणिपुष्पको व्यासश्च परमेश्वरश्च कण्ठी च महारथः। धृष्टद्युम्नः विराटश्च सात्यकीश्च पराजितः द्रौपदद्रुपदेयश्च सर्वस्य पृथिवीपते। सौभद्रश्च महाबाहुः शङ्खं दद्मो पृथक् स्वघोषोदात्तरटानं हृदयानि विदारयत्। नभश्च पृथिवीं चैव मूढवेणुनादयन्। असर्वस्थितं दृष्टदत्तप्रसन्नं कपिध्वज प्रभूते शस्त्रसम्पाते धनुरुद्यम पाण्डव ऋषिकेशं गदावाक्यं मिदमाहमैपते। अर्जुन उवाच सेनयोर्मध्ये रथं स्थापयन्निच्युतो द्रौपदी तान् विखेहं जदुकामानवस्थितान् कर्मया सह यद्वा वीराणासमुद्यमे दस्यमानान्विखेहं दृष्ट्वा नतुरष्टस्य दुर्बुद्धे युद्धे प्रियस्वः। सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं। भीष्मः द्रोणः प्रमुखः तत्सर्वेषां च महीक्षितान् उवाच पार्थप्रचेतान् समवेतान् कुरुनिति। तत्र पश्यन् पार्थपितॄन् पितामहान् आचार्यान् मातॄन् भ्रातॄन् पुत्रान् हंस्तदा शोषणाश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया पुढे आविष्टुब्रवीत्। अर्जुन उवाच दुष्टेन सदनं कृष्णार्जुनं समुपस्थितान् सीदन्ति मम वक्त्राणि मोहं च प्रसृष्यति द्विपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्कृतस्तत्रोच्चैव परिधायते न च शक्नोमि वर्तातं ब्रह्मजीव च मे नमः। निमित्तानि च पश्यामि
हत्वा स्वजनमाहवे नौकांखे विजयमुष्णनोचराज्यं सुखांच किंनो राज्येन गोविंद किंहो उदेदितेन बा जे सामर्थ्ये कांसितं नो राज्यं सुखानि च तोयि मे वर्तितद्युते प्राणं त्यक्त्वा धनानि च आचार्य पुत्रश्च थैवाचट्टामः अतोळाः शत्रुवाः पौत्राः शालाः सम्बन्धिनस्तथा एतन्नतुमिच्छामि निहतोऽपि मधुसूदन पितुर्लोकराज्यस्य गुणमयुक्ते निहते तट्टं काप्तिदेशराधन पापं मे बाश्रयधर्मान् हत्वेता तथायन तस्मान्न कैमन्तु तत्रटं धवन्तवन् सूदनं निकटं गत्वा सुख्यस्याम माधव यद्यप्युते न पश्यन्ति लोभः च चित्तप्रख्यातं मित्रतो वचवातकं कथं न ज्ञास्माभिः पापादस्मै निवेदितं प्रख्यातं स्वपश्यन्ति जनार्दन प्रख्यापणसन्ति प्रधर्मा सनातन धर्मेणैक्य प्रकृष्ण अधर्मे विवर्तिता अधर्माधिपत्कृष्ण प्रदुष्यन्ति प्रक्ष्य शिशुदृष्टासु बाष्टेय जायते वर्णसंकर संकरो नरकायो प्राणाकुलस्य च पतन्ति पितृहस्तं लुप्तपिण्डोदकक्रिया दोष्टैयेति प्रज्ञानं वर्णसंकरकारकै उच्चार्यन्ते जातिधर्माकुलधर्माश्च शाश्वता उष्टन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नेतं वासुभवतीत्यनुसूत्रम् पापं कर्तुं व्यवस्थापयन् तद्राज्यसुखलोभेन हन्तं स्वजनवध्यता यदि माम प्रतीकारमशस्त्रं शस्त्रपाणय धातुराष्टारणे हन्तुस्तन्मे क्षमतरं भवेत् संजोवाच एवमुक्ता संख्ये रथं कौस्तौ भाविशत् विसृज्य सहस्रं चापं शोकसन्दिग्धमानसा प्रथमाध्याय सम्पूर्णम् यदा यदा हि धर्मस्य ज्ञानी भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्मसंस्थापनार्थाय सम्भवामि युगे युगे शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं सिंहं निशानं भद्रं मृत्युमृत्युर्नमाम्यहम्